সাইডে মারু। मानसिक जल संकल्प आरंभ समय आसन नमः पादसन नमः पादशिवपादीयं नमः शिरस्यज्ञं स्वाहा। मानसिक जलजात्रा संकल्प समारे पंचामृतं स्थापयामि पुनः द्वाविंश देवताभ्य शुद्धरूपेण स्नापयामि यदा गन्धीवर नमः। पुष्पाणि वसतः धूपातपुष्पं दीपातपुष्पं सर्वभरणार्थे पुष्पं ओम वनस्पतिरसदिव्यभार्यसुमनोहरम् आधेयं सर्वदेवानुगुणं धूपज सम्मुखे धूपयितं प्रपर्यात्।